ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अभिनवा पाठावल्यां सप्तविंशः पाठः। सप्तविंशः अकारान्तः पुल्लिङ्गः, सप्तविंशः शब्दः, प्रथमा विभक्तिः एकवचनं। पाठः अकारान्तः पुल्लिङ्गः, पाठशब्दः, प्रथमा विभक्तिः एकवचनं। सप्तविंशः विशेषणं, पाठः विशेष्यः। सप्त च विंशतिश्च, सप्तविंशतिः, सप्तविंशतेः पूर्णः सप्तविंशः। 27वां पाठ कुक्कुटः। कुक्कुटः अकारान्तः पुल्लिङ्गः, कुक्कुटशब्दः, प्रथमा विभक्तिः एकवचनं। मुर्गा। एष कुक्कुटोऽस्ति। एषः सर्वनामपुल्लिङ्ग, एतत् शब्दः, प्रथमा विभक्तिः एकवचनं। कुक्कुटः अकारान्तः पुल्लिङ्गः, कुक्कुटशब्दः, प्रथमा विभक्तिः एकवचनं। अस्ति असभुवि धातुः, लट् लकार प्रथमपुरुषः एकवचनम्। एषः विशेषणं, कुक्कुटः विशेष्यः। यह मुर्गा है। अस्य वर्णश्चित्रितः, पिच्छानि वक्राणि, शिखा च कंकतरूपा वर्तते। अस्य सर्वनामपुल्लिङ्ग, इदं शब्दः, षष्ठी विभक्तिः एकवचनं। वर्णः अकारान्तः पुल्लिङ्गः, वर्णशब्दः, प्रथमा विभक्तिः एकवचनं। चित्रितः अकारान्तः पुल्लिङ्गः, चित्रितशब्दः, प्रथमा विभक्तिः एकवचनं। पिच्छानि अकारान्तः नपुंसकलिङ्ग, पिच्छशब्दः, प्रथमा विभक्तिः बहुवचनं। वक्राणि अकारान्तः नपुंसकलिङ्ग, वक्रशब्दः, प्रथमा विभक्तिः बहुवचनं। शिखा आकारान्तः स्त्रीलिङ्गः, शिखाशब्दः, प्रथमा विभक्तिः एकवचनं। च अव्ययः कंकतरूपा आकारान्तः स्त्रीलिङ्गः, कंकतरूपा शब्दः, प्रथमा विभक्तिः एकवचनं। वर्तते वृतुवर्तने धातुः, लट् लकार प्रथमपुरुषः एकवचनं। चित्रितः विशेषणं, वर्णः विशेष्यः। वक्राणि विशेषणं, पिच्छानि विशेष्यः। कंकतरूपा विशेषणं, शिखा विशेष्यः। कंकतस्य रूपं कंकतरूपं, कंकतरूपमिव रूपं यस्याः सा कंकतरूपा। इसका रंग रंग बिरंगा और पंख टेढ़े। कलगी कंघे के रूप के समान है। अस्य मस्तकं सदोन्नतम्। अस्य सर्वनामपुल्लिङ्ग, इदं शब्दः, षष्ठी विभक्तिः एकवचनं। मस्तकम् अकारान्तः नपुंसकलिङ्ग, मस्तकशब्दः, प्रथमा विभक्तिः एकवचनं। सदा अव्ययः उन्नतम् अकारान्तः नपुंसकलिङ्ग, उन्नतशब्दः, प्रथमा विभक्तिः एकवचनं। इसका मस्तक सदा ऊंचा है। उरोभागश्च उत्सेधी। उरोभागः अकारान्तः पुल्लिङ्गः, उरोभागशब्दः, प्रथमा विभक्तिः एकवचनं। च अव्ययः उत्सेधी नकारान्तः पुल्लिङ्गः, उत्सेधिन् शब्दः, प्रथमा विभक्तिः एकवचनं। उरसः भागः, उरोभागः और छाती का भाग ऊपर उठा हुआ। कुक्कुटस्य चंचुः ह्रस्वा पादावपि ह्रस्वौ। कुक्कुटस्य अकारान्तः पुल्लिङ्गः, कुक्कुटशब्दः, षष्ठी विभक्तिः एकवचनं। चंचुः उकारान्तः स्त्रीलिङ्गः, चंचुशब्दः, प्रथमा विभक्तिः एकवचनं। ह्रस्वा आकारान्तः स्त्रीलिङ्गः, ह्रस्वा शब्दः, प्रथमा विभक्तिः एकवचनं। पादौ अकारान्तः पुल्लिङ्गः, पादशब्दः, प्रथमा विभक्तिः द्विवचनम्। अपि अव्ययः ह्रस्वौ अकारान्तः पुल्लिङ्गः, ह्रस्वशब्दः, प्रथमा विभक्तिः द्विवचनम्। ह्रस्वा विशेषणं, चंचुः विशेष्यः। ह्रस्वौ विशेषणं, पादौ विशेष्यः। मुर्गे की चोंच छोटी और पैर भी छोटे। क्षेत्रपालाः कुक्कुटं पालयन्ति। क्षेत्रपालाः अकारान्तः पुल्लिङ्गः, क्षेत्रपालशब्दः, प्रथमा विभक्तिः बहुवचनं। कुक्कुटम् अकारान्तः पुल्लिङ्गः, कुक्कुटशब्दः, द्वितीया विभक्तिः एकवचनं। पालयन्ति पालरक्षणे धातुः, लट् लकार प्रथमपुरुषः बहुवचनं। किसान मुर्गे को पालते हैं। कुक्कुटस्य भार्या कुक्कुटी। कुक्कुटस्य अकारान्तः पुल्लिङ्गः, कुक्कुटशब्दः, षष्ठी विभक्तिः एकवचनं। भार्या आकारान्तः स्त्रीलिङ्गः, भार्याशब्दः, प्रथमा विभक्तिः एकवचनं। कुक्कुटी ईकारान्तः स्त्रीलिङ्गः, कुक्कुटी शब्दः, प्रथमा विभक्तिः एकवचनं। मुर्गे की पत्नी मुर्गी। तस्याः बहवः शावकाः जायन्ते।
तस्याः सर्वनाम स्त्रीलिंग तत्शब्दः षष्ठी विभक्तिः एकवचनं। बहवः उकारान्तः सर्वनाम पुल्लिंग बहुशब्दः प्रथमा विभक्तिः बहुवचनं। शावकाः अकारान्तः पुल्लिंगः शावकशब्दः प्रथमा विभक्तिः बहुवचनं। जायन्ते जनि प्रादुर्भावे धातुः लट्लकार प्रथमपुरुषः बहुवचनं। बहवः विशेषणम शावकाः विशेष्यः, उसके बहुत सारे बच्चे होते हैं। कुक्कुट्याः वर्णो धूसरः, कुक्कुट्याः ईकारान्तः स्त्रीलिंगः कुक्कुटी शब्दः षष्ठी विभक्तिः एकवचनं। वर्णः अकारान्तः पुल्लिंगः वर्णशब्दः प्रथमा विभक्तिः एकवचनं। धूसरः अकारान्तः पुल्लिंगः धूसर शब्दः प्रथमा विभक्तिः एकवचनं। मुर्गी का रंग भूरा, तस्याः आकृतिः अपि न कुक्कुटस्य आकृतिवत् रुचिरा। तस्याः सर्वनाम स्त्रीलिंग तत्शब्दः षष्ठी विभक्तिः एकवचनं। आकृतिः इकारान्तः स्त्रीलिंगः आकृतिशब्दः प्रथमा विभक्तिः एकवचनं। अपि अव्ययः न अव्ययः कुक्कुटस्य अकारान्तः पुल्लिंगः कुक्कुटशब्दः षष्ठी विभक्तिः एकवचनं। आकृतिवत् अव्ययः रुचिरा आकारान्तः स्त्रीलिंगः रुचिरा शब्दः प्रथमा विभक्तिः एकवचनं। उसकी आकृति भी मुर्गे के रूप के समान सुंदर नहीं। कुक्कुटः प्रभाते सूर्योदयात् प्राग रवं करोति। कुक्कुटः अकारान्तः पुल्लिंगः कुक्कुटशब्दः प्रथमा विभक्तिः एकवचनं। प्रभाते अकारान्तः पुल्लिंगः प्रभातशब्दः सप्तमी विभक्तिः एकवचनं। सूर्योदयात् अकारान्तः पुल्लिंगः सूर्योदय शब्दः पंचमी विभक्तिः एकवचनं। प्राक् अव्ययः रवम् अकारान्तः पुल्लिंगः रवशब्दः द्वितीया विभक्तिः एकवचनं। करोति डुक्रियकरणे धातुः लट्लकार प्रथमपुरुषः एकवचनं। सूर्यस्य उदयः सूर्योदयः तस्मात् सूर्योदयात्। मुर्गा प्रातःकाल सूर्योदय से पहले शब्द करता है। स एव उषः कालः, सः सर्वनाम पुल्लिंग तत्शब्दः प्रथमा विभक्तिः एकवचनं। एव अव्ययः उषः कालः अकारान्तः पुल्लिंगः उषः कालशब्दः प्रथमा विभक्तिः एकवचनं। सः विशेषणम् उषः कालः विशेष्यः। उषसः कालः उषः कालः, वही उषा काल है। तस्य रवं श्रुत्वा उद्यमशीलः कृषीवलः शयनादुत्तिष्ठति स्वकार्यं चारभते। तस्य सर्वनाम पुल्लिंग तत्शब्दः षष्ठी विभक्तिः एकवचनं। रवम् अकारान्तः पुल्लिंगः रवशब्दः द्वितीया विभक्तिः एकवचनं। श्रुत्वा अव्ययः उद्यमशीलः अकारान्तः पुल्लिंगः उद्यमशील शब्दः प्रथमा विभक्तिः एकवचनं। कृषीवलः अकारान्तः पुल्लिंगः कृषीवल शब्दः प्रथमा विभक्तिः एकवचनं। शयनात् अकारान्तः नपुंसकलिंग शयन शब्दः पंचमी विभक्तिः एकवचनं। उत्तिष्ठति उत्पूर्वक स्थागति निवृत्त धातुः लट्लकार प्रथमपुरुषः एकवचनं। स्वकार्यम् अकारान्तः नपुंसकलिंग स्वकार्य शब्दः द्वितीया विभक्तिः एकवचनं। च अव्ययः आरभते आङ्पूर्वक रभराभस्य धातुः लट्लकार प्रथमपुरुषः एकवचनं। उद्यमशीलः विशेषणं कृषीवलः विशेष्यः। उद्यमः शीलं यस्य सः उद्यमशीलः। कृषिरस्यास्तीति कृषीवलः। परिश्रमी किसान उसके शब्द को सुनकर सोने से उठता है और अपने कार्य को आरंभ करता है। अथ कदाचित् कोऽपि कृषीवलः स्वक्षेत्रे अवसत्। अथ अव्ययः कदाचित् अव्ययः कः सर्वनाम पुल्लिंग किं शब्दः प्रथमा विभक्तिः एकवचनम्। अपि अव्ययः कृषीवलः अकारान्तः पुल्लिंगः कृषीवल शब्दः प्रथमा विभक्तिः एकवचनं। स्वक्षेत्रे अकारान्तः नपुंसकलिंगः स्वक्षेत्र शब्दः सप्तमी विभक्तिः एकवचनम्। अवसत् वसनिवासे धातुः लङ् लकार प्रथमपुरुषः एकवचनम्। स्वस्य क्षेत्रं स्वक्षेत्रं तस्मिन् स्वक्षेत्रे। कः विशेषणं कृषीवलः विशेष्यः। किसी समय कोई किसान अपने खेत में निवास किया। लघ्वासीत् तस्य उटजम्। लघु उकारान्तः नपुंसकलिंग लघु शब्दः प्रथमा विभक्तिः एकवचनम्। आसीत् अस भुवि धातुः लट् लकार प्रथमपुरुषः एकवचनं। तस्य सर्वनाम पुल्लिंग तत्शब्दः षष्ठी विभक्तिः एकवचनम्। उटजम् अकारान्तः नपुंसकलिंग उटज शब्दः प्रथमा विभक्तिः एकवचनम्।
लघु विशेषणम उटजम विशेष्यः, उसकी कुटिया छोटी थी। तत्र कुक्कुटकुलं सारमेयं धेनुं द्वौ बलिवर्दौ च स पालयति स्म। तत्र अव्ययः कुक्कुटकुलम्, अकारान्तः नपुंसकलिङ्ग कुक्कुटकुल शब्दः द्वितीया विभक्तिः एकवचनं, सारमेयम् अकारान्तः पुल्लिङ्गः सारमेय शब्दः द्वितीया विभक्तिः एकवचनं, धेनुम् उकारान्तः स्त्रीलिङ्गः धेनु शब्दः द्वितीया विभक्तिः एकवचनं, द्वौ सर्वनाम पुल्लिङ्ग द्विशब्दः द्वितीया विभक्तिः द्विवचनं, बलिवर्दौ अकारान्तः पुल्लिङ्गः बलिवर्द शब्दः द्वितीया विभक्तिः द्विवचनं, च अव्ययः सः सर्वनाम पुल्लिङ्ग तत्शब्दः प्रथमा विभक्तिः एकवचनं, पालयति पालरक्षणे धातुः लट् लकार प्रथमपुरुषः एकवचनं, स्म अव्ययः। कुक्कुटस्य कुलं कुक्कुटकुलं, तत् कुक्कुटकुलं। वहाँ वह मुर्गों को, कुत्ते को, गाय को और 2 बैलों को पालता था। तत्र कस्मिंश्चित् दिने अतीते मध्यरात्रौ उटजस्य समीपम् आगतः कश्चित् व्याघ्रः। तत्र अव्ययः कस्मिंश्चित् अव्ययः, दिने अकारान्तः नपुंसकलिङ्ग दिनशब्दः सप्तमी विभक्तिः एकवचनं, अतीते अकारान्तः नपुंसकलिङ्ग अतीतशब्दः सप्तमी विभक्तिः एकवचनं, मध्यरात्रौ इकारान्तः स्त्रीलिङ्गः मध्यरात्रिशब्दः सप्तमी विभक्तिः एकवचनं, उटजस्य अकारान्तः नपुंसकलिङ्ग उटजशब्दः षष्ठी विभक्तिः एकवचनं, समीपम अकारान्तः नपुंसकलिङ्ग समीपशब्दः द्वितीया विभक्तिः एकवचनं, आगतः अकारान्तः पुल्लिङ्गः आगतशब्दः प्रथमा विभक्तिः एकवचनं, कश्चित् अव्ययः व्याघ्रः अकारान्तः पुल्लिङ्गः व्याघ्रशब्दः प्रथमा विभक्तिः एकवचनं, कस्मिंश्चित् विशेषणं दिने विशेष्यः, अतीते विशेषणम्, आगतः विशेषणं व्याघ्रः विशेष्यः। रात्रेः मध्यम मध्यरात्रिः, तस्यां मध्यरात्रौ, वहाँ किसी समय दिन बीतने पर मध्यरात्रि में कुटिया के समीप कोई व्याघ्र आया। तस्य गन्धेन त्रस्ता सा धेनुः तौ बलिवर्दौ स सारमेयश्च। तस्य सर्वनाम पुल्लिङ्ग तत्शब्दः षष्ठी विभक्तिः एकवचनं, गन्धेन अकारान्तः पुल्लिङ्गः गन्धशब्दः तृतीया विभक्तिः एकवचनं, त्रस्ता अकारान्तः पुल्लिङ्गः त्रस्तशब्दः प्रथमा विभक्तिः बहुवचनं, सा सर्वनाम स्त्रीलिङ्ग तत्शब्दः प्रथमा विभक्तिः एकवचनं, धेनुः उकारान्तः स्त्रीलिङ्गः धेनुशब्दः प्रथमा विभक्तिः एकवचनं, तौ सर्वनाम पुल्लिङ्ग तत्शब्दः प्रथमा विभक्तिः द्विवचनं, बलिवर्दौ अकारान्तः पुल्लिङ्गः बलिवर्दशब्दः प्रथमा विभक्तिः द्विवचनं, स सर्वनाम पुल्लिङ्ग तत्शब्दः प्रथमा विभक्तिः एकवचनं, सारमेयः अकारान्तः पुल्लिङ्गः सारमेयशब्दः प्रथमा विभक्तिः एकवचनं, च अव्ययः। सा विशेषणं धेनुः विशेष्यः, तौ विशेषणं बलिवर्दौ विशेष्यः, सः विशेषणं सारमेयः विशेष्यः। उसके गंध से वह गाय, वे दोनों बैल और वह कुत्ता डरे। तेषां कोलाहलेन प्रबोधितः सः कृषीवलः बहिरागच्छत् सर्वतो अवालोकयच्च। तेषां सर्वनाम पुल्लिङ्ग तत्शब्दः षष्ठी विभक्तिः बहुवचनं, कोलाहलेन अकारान्तः पुल्लिङ्गः कोलाहलशब्दः तृतीया विभक्तिः एकवचनं, प्रबोधितः अकारान्तः पुल्लिङ्गः प्रबोधितशब्दः प्रथमा विभक्तिः एकवचनं, सः सर्वनाम पुल्लिङ्ग तत्शब्दः प्रथमा विभक्तिः एकवचनं, कृषीवलः अकारान्तः पुल्लिङ्गः कृषीवलशब्दः प्रथमा विभक्तिः एकवचनं, बहिः अव्ययः आगच्छत् गम्लृ गतौ धातुः लङ्लकार प्रथमपुरुषः एकवचनं, सर्वतः अव्ययः अवालोकयत् अवपूर्वक लोकृ दर्शने धातुः लङ्लकार प्रथमपुरुषः एकवचनं, च अव्ययः। प्रबोधितः सः विशेषणे, कृषीवलः विशेष्यः। उनके कोलाहल से जागा हुआ वह किसान बाहर आया और सब और देखा। अचिरेण तेन दृष्टः सः व्याघ्रः, अचिरेण अव्ययः, तेन सर्वनाम पुल्लिङ्ग तत्शब्दः तृतीया विभक्तिः एकवचनं, दृष्टः अकारान्तः पुल्लिङ्गः दृष्टशब्दः प्रथमा विभक्तिः
एकवचनं सः सर्वनाम पुल्लिङ्ग तत् शब्दः प्रथमा विभक्तिः एकवचनं व्याघ्रः अकारान्तः पुल्लिङ्गः व्याघ्रशब्दः प्रथमा विभक्तिः एकवचनं शीघ्र ही उसके द्वारा वह व्याघ्र देखा गया तदा धेनुं सारमेयं च स उटजस्य अन्तर्भागम् अनयत् तदा अव्ययः धेनुम् उकारान्तः स्त्रीलिङ्गः धेनुशब्दः द्वितीया विभक्तिः एकवचनं सारमेयम् अकारान्तः पुल्लिङ्गः सारमेयशब्दः द्वितीया विभक्तिः एकवचनं च अव्ययः सः सर्वनाम पुल्लिङ्ग तत् शब्दः प्रथमा विभक्तिः एकवचनं उटजस्य अकारान्तः नपुंसकलिङ्ग उटजशब्दः षष्ठी विभक्तिः एकवचनं अन्तर्भागम् अकारान्तः पुल्लिङ्गः अन्तर्भागशब्दः द्वितीया विभक्तिः एकवचनम् अनयत् णीय प्रापणे धातुः लङ्लकार प्रथमपुरुषः एकवचनं तब वह गाय को और कुत्ते को कुटिया के अंदर ले गया बलिवर्दौ तत्र नेतुं नासीत् तस्यावसरः बलिवर्दौ अकारान्तः पुल्लिङ्गः बलिवर्दशब्दः द्वितीया विभक्तिः द्विवचनं तत्र अव्ययः नेतुम् अव्ययः न अव्ययः आसीत् असभुवि धातुः लङ्लकार प्रथमपुरुषः एकवचनं तस्य सर्वनाम पुल्लिङ्ग तत् शब्दः षष्ठी विभक्तिः एकवचनम् अवसरः अकारान्तः पुल्लिङ्गः अवसरशब्दः प्रथमा विभक्तिः एकवचनं वहाँ बैलों को ले जाने के लिए उसको अवसर नहीं था समीपमागतं व्याघ्रं दृष्ट्वा कृषिवलः भीतिग्रस्तः उच्चैः आक्रोशत् समीपम् अकारान्तः नपुंसकलिङ्ग समीपशब्दः द्वितीया विभक्तिः एकवचनम् आगतम् अकारान्तः पुल्लिङ्गः आगतशब्दः द्वितीया विभक्तिः एकवचनं व्याघ्रम् अकारान्तः पुल्लिङ्गः व्याघ्रशब्दः द्वितीया विभक्तिः एकवचनं दृष्ट्वा अव्ययः कृषिवलः अकारान्तः पुल्लिङ्गः कृषिवलशब्दः प्रथमा विभक्तिः एकवचनं भीतिग्रस्तः अकारान्तः पुल्लिङ्गः भीतिग्रस्तशब्दः प्रथमा विभक्तिः एकवचनम् उच्चैः अव्ययः आक्रोशत् कृश आह्वाने रोदने च धातुः लङ्लकार प्रथमपुरुषः एकवचनम् आगतं विशेषणं व्याघ्रं विशेष्यः भीतिग्रस्तः विशेषणं कृषिवलः विशेष्यः भीत्याग्रस्तः भीतिग्रस्तः पास आए हुए व्याघ्र को देखकर किसान डरा हुआ ऊंचा चिल्लाया प्राक्षिपच्च तम प्रति उपलान प्राक्षिपत् प्रपूर्वक क्षिप प्रेरणे धातुः लङ्लकार प्रथमपुरुषः एकवचनं च अव्ययः तम सर्वनाम पुल्लिङ्ग तत्शब्दः द्वितीया विभक्तिः एकवचनं प्रति अव्ययः उपलान अकारान्तः पुल्लिङ्गः उपलशब्दः द्वितीया विभक्तिः बहुवचनम् और उसकी ओर पत्थरों को फेंका तथापि व्याघ्रो दूरं नापासरत् तथा अव्ययः अपि अव्ययः व्याघ्रः अकारान्तः पुल्लिङ्गः व्याघ्रशब्दः प्रथमा विभक्तिः एकवचनं दूरम् अव्ययः न अव्ययः अपासरत् अपपूर्वक श्रीगतौ धातुः लङ्लकार प्रथमपुरुषः एकवचनं फिर भी व्याघ्र दूर नहीं हटा तत्रैव स्थित्वा बलिवर्दं हर्तुं कमपि उपायम् अचिन्तयत् तत्र अव्ययः एव अव्ययः स्थित्वा अव्ययः बलिवर्दम् अकारान्तः पुल्लिङ्गः बलिवर्दशब्दः द्वितीया विभक्तिः एकवचनं हर्तुम् अव्ययः कम् सर्वनाम पुल्लिङ्ग किं शब्दः द्वितीया विभक्तिः एकवचनम् अपि अव्ययः उपायम् अकारान्तः पुल्लिङ्गः उपायशब्दः द्वितीया विभक्तिः एकवचनम् अचिन्तयत् चिति संजाने धातुः लङ्लकार प्रथमपुरुषः एकवचनम् वहीं पर ठहरकर बैल को मारने के लिए किसी उपाय को सोचा कृषिवलः न किमपि अन्यत् कर्तुं समर्थः इति मत्वा व्याघ्रः बलिवर्दं प्रत्यभ्यद्रवत् कृषिवलः न किमपि अन्यत् कर्तुं समर्थः इति मत्वा व्याघ्रो बलिवर्दं प्रत्यभ्यद्रवत् कृषिवलः अकारान्तः पुल्लिङ्गः कृषिवलशब्दः प्रथमा विभक्तिः एकवचनं न अव्ययः किं सर्वनाम नपुंसकलिङ्ग किं शब्दः द्वितीया विभक्तिः एकवचनम् अपि अव्ययः अन्यत् सर्वनाम नपुंसकलिङ्ग अन्यत् शब्दः द्वितीया विभक्तिः एकवचनं कर्तुम् अव्ययः समर्थः अकारान्तः पुल्लिङ्गः समर्थः शब्दः प्रथमा विभक्तिः एकवचनम् इति अव्ययः
मत्वा अव्ययः व्याघ्रः अकारान्तः पुल्लिङ्गः व्याघ्रशब्दः प्रथमा विभक्तिः एकवचनं बलिवर्दम् अकारान्तः पुल्लिङ्गः बलिवर्दशब्दः प्रथमा विभक्तिः द्वितीया विभक्तिः एकवचनं प्रति अव्ययः अभ्यद्रवत् अभिपूर्वक द्रुगति स्थैर्ययोः धातुः लङ्लकार प्रथमपुरुषः एकवचनं। किसान और कुछ करने को समर्थ नहीं ऐसा मानकर बाघ बैल की ओर दौड़ा। तस्मिन्नेव क्षणे उटजस्थः कुक्कुटः उच्चैः रवम् अकरोत्। तस्मिन् सर्वनाम पुल्लिंग तत्शब्दः सप्तमी विभक्तिः एकवचनम् एव अव्ययः क्षणे अकारान्तः पुल्लिङ्गः क्षणशब्दः सप्तमी विभक्तिः एकवचनम् उटजस्थः अकारान्तः पुल्लिङ्गः उटजस्थशब्दः प्रथमा विभक्तिः एकवचनं कुक्कुटः अकारान्तः पुल्लिङ्गः कुक्कुटशब्दः प्रथमा विभक्तिः एकवचनम् उच्चैः अव्ययः रवम् अकारान्तः पुल्लिङ्गः रवशब्दः द्वितीया विभक्तिः एकवचनम् अकरोत् डुक्रियकरणे धातुः लङ्लकार प्रथमपुरुषः एकवचनम्। तस्मिन् विशेषणं क्षणे विशेष्यः उटजस्थः विशेषणं कुक्कुटः विशेष्यः। उटजे तिष्ठति इति उटजस्थः। उसी क्षण कुटिया में स्थित मुर्गा ऊंचा शब्द किया। तेन अपरिचितेन रवेण संत्रस्तः सत्वरं पलायितः स व्याघ्रः। तेन सर्वनाम पुल्लिंग तत्शब्दः तृतीया विभक्तिः एकवचनम् अपरिचितेन अकारान्तः पुल्लिंगः अपरिचित शब्दः तृतीया विभक्तिः एकवचनम् रवेण अकारान्तः पुल्लिंगः रवशब्दः तृतीया विभक्तिः एकवचनं संत्रस्तः अकारान्तः पुल्लिंगः संत्रस्तशब्दः प्रथमा विभक्तिः एकवचनं सत्वरम् अव्ययः पलायितः अकारान्तः पुल्लिंगः पलायितशब्दः प्रथमा विभक्तिः एकवचनं सः सर्वनाम पुल्लिंग तत्शब्दः प्रथमा विभक्तिः एकवचनं व्याघ्रः अकारान्तः पुल्लिंगः व्याघ्रशब्दः प्रथमा विभक्तिः एकवचनं तेन अपरिचितेन विशेषणे रवेण विशेष्यः संत्रस्तः पलायितः सः विशेषणानि व्याघ्रः विशेष्यः। न परिचितः अपरिचितः तेन अपरिचितेन उस अपरिचित शब्द से संत्रस्त वह व्याघ्र शीघ्र भाग गया। एवं तेन कुक्कुटेन निवारितं कृषिवलस्य संकटम् एवं अव्ययः तेन सर्वनाम पुल्लिंग तत्शब्दः तृतीया विभक्तिः एकवचनं कुक्कुटेन अकारान्तः पुल्लिंगः कुक्कुटशब्दः तृतीया विभक्तिः एकवचनं निवारितम् अकारान्तः नपुंसकलिंग निवारितशब्दः प्रथमा विभक्तिः एकवचनं कृषिवलस्य अकारान्तः पुल्लिंगः कृषिवलशब्दः षष्ठी विभक्तिः एकवचनं संकटम् अकारान्तः नपुंसकलिंग संकटशब्दः प्रथमा विभक्तिः एकवचनं तेन विशेषणं कुक्कुटेन विशेष्यः निवारितं विशेषणं संकटं विशेष्यः। इस प्रकार उस मुर्गे के द्वारा किसान का संकट निवारण किया गया।